ओम यदयादम्बहदगो दोर्याया आत्रिक्लेन दगोदलमित्तमानो त्वमिदेवा विष्णो नादिनोजो हमीमिदोनं समागतस्वाहा लिमित्वर्गी मदामित्रों सुविदत्नामो अबीर्यमे नियतनमादम्बरन्ति स्वाहा विक्रममच्चां सत्ययो दुर्गां देवीं शरणमहं प्रपद्ये सरलसरलेन मत्स्वाहा ओम नमः विष्णु विक्रमे त्रेधानदेवनो तमोषमस्किमागो स्वाहा ओम विक्रमक्षां उदानोवरे स्वाहा प्रक्रिया भागं शुरु भागं शोत् निवृत्तिवृतोरथं धनगं रथान्तरात् प्रजापति आदौर्वाय प्रजां पुत्रकामाय यातयामास एतञ्जदो रात्रं पश्यत्तमाह रत्तेना यज ततदो वै तस्य चत्वारो रूपेभ्यालभजे अधिक्षरस्वमद्दीर्घम् अतिकृष्णमत्यगं फलम् अतिशक्लमति कृष्णम् अतिशक्लमति लोमिषम् जय भवानी जय भवानी जय भवानी जय भवानी जय भवानी ఎన్నో పెళ్లిలకు పోతాం, ఎన్నో కార్యక్రమాలకు పోతాం, ప్రతిష్ట ఏందో బాగా ఉంటుంది.